अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये श्रीमते रामानुजाय नमः श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुहोदराशेषावद्यः परमखपदो वाङ्मनसयोः भूमिर्भूमिर्यो दृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते अथ वेदान्तदीपे प्रथमाध्यायस्य तृतीये पादे दशमम् अधिकरणम् अतः दशमं नास्तु एका अवशिष्टमधिकरणम् अच्छा नवमं प्रमिताधिकरणशेषरूपमधिकरणम् प्रमिताधिकरणशेषाधिकरणम् इति वक्तुं शक्यते कम्पनात् ज्योतिर्दर्शनात् इति सूत्रद्वयात्मकम् इदम् अधिकरणम् प्रमिताधिकरणस्य यो विषयः स एव विषयः तस्यैव अनुवर्तनम् अथवा परिपूर्तिः इत्यर्थः प्रासङ्गिकं परिसमाप्य प्रकृतं परिसमापयति कम्पनात् ज्योतिर्दर्शनात् तर्हि तत्र प्रमिताधिकरण आरम्भे तदुपरि अभिवादरायणः सम्भवात् विरोधः कर्मणीति चेन्नानेकप्रतिपत्तेर्दर्शनात् शब्द इति चेन्नादः प्रभवात् प्रत्यक्षानुमानाभ्यां समाननामरूपत्वाच्चावृत्तावप्यविरोधो दर्शनात् स्मृतेश्च इति सूत्रचतुष्टयस्य अनुवर्तनो भागः अयं तत्र सूत्रद्वयं कम्पनात् ज्योतिर्दर्शनादिति आहत्य प्रमिताधिकरणे सूत्रषट्कम् इति वक्तुं शक्यते तत्र अङ्गुष्ठप्रमितत्वमेव खलु आगतमासीत् तदाधारेण उपपादयति अत्र एवञ्च नैव तत्तु देवताधिकरणमासीत् प्रमिताधिकरणे तत् सूत्रं शब्दादेव प्रमितया प्रमितः हृद्यपेक्षया तु मनुष्याधिकारत्वात् इति सूत्रद्वयमासीत् तत्सूत्रद्वयम् इदानीम् एतत् सूत्रद्वयं कम्पनात् ज्योतिर्दर्शनादिति अतः अङ्गुष्ठमात्रः पुरुषः ज्योतिरिवाधूमकः इत्याकारकं यत् विषयवाक्यं वर्तते तदेव अत्र अस्य अधिकरणस्य विषयः कठोपनिषद्वाक्यम् अतः अङ्गुष्ठप्रमितः परमात्मा एव इत्येवं रूपेण निर्धार्य प्रतिपाद्यते तदेव अनुवर्तयति अत्र इदानीम् अङ्गुष्ठप्रमितः परमात्मैव इत्येवं तु प्रोक्तं तत्र अङ्गुष्ठप्रमितः हृदयगुहान्तर्वर्तित्वेन रूपेण उक्तः तदानीं मध्ये उपासने हृद्यपेक्षया तु मनुष्याधिकारत्वादित्युक्तं तत्र हृद्यन्तर्वर्तित्वेन रूपेण अङ्गुष्ठमात्रत्वं प्रोक्तं कुतः इति चेत् उपासने मनुष्याणाम् अधिकारस्य सत्त्वात् मनुष्यस्य हृदयं तदा अङ्गुष्ठप्रमितं वर्तते अतः अङ्गुष्ठप्रमितत्वम् इत्येवं रूपेण प्रोक्तम् इत्यागतम् तर्हि अङ्गुष्ठप्रमितत्वं परमपुरुषस्यैव इति तु स्पष्टमभूत्
मनुष्याधिकारः इत्युक्तं खलु उपासने तर्हि मनुष्याणामेव अधिकारः वा देवतानां कृते अधिकारो नास्ति वा इति मध्ये देवताधिकरणम् आरब्धम् देवताधिकरणम् आरब्धम् अतः देवतानां मध्येपि वसूनां कृते मधुविद्यायाम् अधिकारो अस्ति न वा इत्येवं रूपेण विचारः आगतः तदनन्तरं मनुष्याणाम् अधिकारो अस्ति देवानां कृतेपि अधिकारो अस्ति देवानां मध्ये वसूनां कृतेपि मधुविद्यायाम् अधिकारः अनिवार्यः वर्तते एव इति तु सिद्धं परन्तु मनुष्याणां मध्ये त्रैवर्णिकानां कृते तु भवतु नाम शूद्राणां कृते किम् अधिकारो अस्ति उत न इति विचारः आगतः तदानीं त्रैवर्णिकानां कृते एव अधिकारः उपासने इत्येवं रूपेण विद्यमानत्वात् ब्रह्मविद्यायाम् अधिकारिणः इमे एव इत्येवं रूपेण उपपादितम् एवं चेत् प्राङ्गुष्ठप्रमितत्वं प्रोक्तं खलु तत्परिपूरणीयं तत्परिसमापनीयम् अतः परिसमाप्तिसूचकम् अपरं सूत्रद्वयं तत् कम्पनात् ज्योतिर्दर्शनादिति आहत्य अत्र अस्मिन् अधिकरणे शब्दादेव प्रमितः हृद्यपेक्षया तु मनुष्याधिकारत्वात् कम्पनात् एवञ्च ज्योतिर्दर्शनादिति सूत्रचतुष्टयम् इति वक्तुं शक्यते अङ्गुष्ठप्रमितप्रकरणमध्ये यदिदं किञ्च जगत्सर्वं प्राणयेजति निःसृतं महद्भयं वज्रमुद्यतं भयादस्याग्निस्तपति भयात्तपति सूर्यः इत्यादौ प्राणशब्दनिर्दिष्टा अङ्गुष्ठप्रमितजनित भयनिमित्तात् अग्निवायुसूर्यप्रभृति कृत्स्नजगत्कम्पनात् श्रूयमाणात् अङ्गुष्ठप्रमितः परमात्मैव इति निश्चीयते ज्योतिर्दर्शनात् अस्मिन्नेव प्रकरणे तत्सम्बन्धितया न तत्र सूर्यो भाति इत्यारभ्य तस्य भासा सर्वमिदं विभाति इति सर्वेषां छादकस्य अनवधिकातिशय भाशब्द अनवधिकातिशयस्य भाशब्द अभिहितस्य ब्रह्मभूतस्य परस्य ज्योतिषो दर्शनाच्च अङ्गुष्ठप्रमितः परमात्मा अंगुष्ठप्रमितः परमात्मा कुतः कम्पनात् अत्र जगदिदं कम्पते यत्किञ्च इदं जगत्सर्वं प्राण एजति निःसृतं महद्भयं वज्रमुद्यतम् इति प्राणशब्देन निर्दिष्टः सः परमपुरुषः जगतीतले यत्किञ्चिदपि वर्तते तत्सर्वमपि प्राणाधारितं प्राणाधारितमिति चेत् प्राणशब्दनिर्दिष्ट परब्रह्माधारितं तदाधारेणैव एजते एजृकम्पने एजृधातोः कम्पनम् इत्यर्थः प्राणस्य आधारेणैव किञ्चिदपि कम्पनादिकं कर्तुं प्रभवति नाम स्वकीयं निखिलमपि तदाधारितम् इति वक्तुम् उपपादयति एतस्य प्राणशब्दनिर्दिष्टस्य परब्रह्मतत्त्वस्य भयादेव सर्वं स्वस्वकार्यं निर्वहति वयमपि एवमेव परमपुरुषस्य भयादेव स्वकीयं नित्यनैमित्तिकादिकं निखिलमपि कर्म कुर्वन्तो भवामः वयं किं देवताः अपि देवताः इति किं वायुः अग्निः सूर्यः चन्द्रमाः ग्रहाः नक्षत्राणि सर्वाण्यपि जगति तदे परमपुरुषस्य तस्य परब्रह्मतत्त्वस्य प्राणशब्दनिर्दिष्टस्य भीत्या एव सः आयुधम् उपरिष्टात् उत्थाय एव अवतिष्ठते वज्रम् उद्यतं वज्रम् आयुधम् इत्यर्थः यथा इन्द्रस्य आयुधम् उद्यतं भवति चेत् भीतिर्भवति यस्य कस्यापि हस्ते आयुधो भवति चेत् उद्धृत आयुधः भवति चेत् तदानीं भीतिरेव भवति
एवमेव परमपुरुषः अपि स्वहस्ते शङ्खचक्रादि पञ्चायुधधारी एव सर्वदा वर्तते। तत्रापि चक्रादिकं बहुत्र प्रयोगचक्ररूपेणापि अवतिष्ठते। नाम सिद्धहस्तः तदर्थम् एवं रूपेण अवतिष्ठते। अतः उद्यत वज्रहस्तात् तस्मात् एते सर्वेपि भीताः भवन्तः स्वकीयं कार्यं निर्वहन्ति। अतः स्पष्टयति महद्भयं वज्रमुद्यतं भयादस्य अग्निः तपति। तथैव वाक्यं कठोपनिषदि एव। अस्य परमपुरुषस्य परब्रह्मतत्त्वस्य अंगुष्ठप्रमितत्वेन रूपेण उक्तस्य तस्य भयात् अयम् अग्निः तपति, अयं सूर्यः तपति, इयं चन्द्रमाः सर्वेपि ग्रहनक्षत्रताराणि सर्वाण्यपि इति प्राणशब्दनिर्दिष्ट अंगुष्ठप्रमितः यः वर्तते तज्जनितभयनिमित्तादेव तज्जनितभयादेव एते अग्निवायु सूर्यप्रभृति कृत्स्न जगत् कंपनात् जगत्कम्पनमेव एतस्य परस्तादेव भवति इत्येव श्रूयते। एवं तस्मिन्नेव प्रकरणे श्रूयमाणत्वादपि हेतोः अयम् अंगुष्ठप्रमितः परमात्मा एव इति निर्णयः। अतः वदति कंपनादपि तदीयं कंपनमेव तत्र अभिहितम्। अतः कस्य कंपनात्? परमपुरुषस्य कंपनात्। अतः अंगुष्ठप्रमितः परमपुरुषः एव इति परमात्मैव इति निश्चीयते। न केवलं तावदेव ज्योतिश्शब्देनापि तत्र श्रुतिः श्रूयते। ज्योतिः इत्यपि दर्शनात् अंगुष्ठप्रमितः कीदृशः इति चेत् ज्योतिस्वरूपः। तत्तादृशं ज्योतिस्वरूपत्वम् अन्येषामपि ज्योतिःप्रदायकत्वेन रूपेण विद्यमानज्योतिस्वरूपत्वं परमपुरुषस्यैव सम्भवति। अतः ज्योतिः अस्मिन्नेव प्रकरणे तत्सम्बन्धितया न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः। तर्हि तस्य भासा सर्वमिदं विभाति। अतः सूर्यचन्द्र अग्निवायुवादीनां च ज्योतिषा किमपि न भाति, अपि तु तस्य भासा सर्वमिदं विभाति। तदीय अंगुष्ठप्रमित परमपुरुषस्य परमात्मनः भाः नाम प्रकाशः, तस्य प्रकाशस्य परस्तादेव इदम् अग्निवायुवादिकं निखिलमपि अग्न्यादिकं सूर्यादिकं तारकादिकं चन्द्रादिकं निखिलमपि भाति इति सर्वमिदं विभाति इति सर्वेषां छादकस्य अनवधिकातिशयस्य अन्यस्य यस्य कस्यापि प्रकाशः वर्तते चेत् तं प्रकाशं एषः प्रकाशः छादयति। सत्यं खलु? महान् प्रकाशः लघुतरप्रकाशं छादयति, आच्छादयति। तत्तादृशः प्रकाशः अस्य। अतः अस्य प्रकाशः अनवधिकातिशयप्रकाशः। अस्य प्रकाशस्य इयती अवधिः इयत्ता परिमितिः नास्ति। अतः अनवधिकातिशयभाः नाम प्रकाशः। तादृशभाशब्द अभीतः परब्रह्मभूतः परमपुरुषः तस्य परस्य परमपुरुषस्य ज्योतिषः एव तत्र दर्शनात् श्रुतौ श्रूयमाणत्वाद् अपि हेतोः अंगुष्ठप्रमितः अत्र परमात्मा एव न तु तस्मादन्यः। अतः प्रमिताधिकरणे अंगुष्ठप्रमितत्वेन रूपेण अभीतः अंगुष्ठप्रमितत्वेन रूपेण परमपुरुषः परमात्मा परब्रह्मैव इति निश्चितः इत्यर्थः, निर्णयः कृतः। इत्थञ्च शब्दादेव प्रमितः तद्यपेक्षया तु मनुष्याधिकारत्वात् कंपनात् ज्योतिर्दर्शनात् इति सूत्रचतुष्टयात्मकं प्रमिताधिकरणं सम्पूर्णम्।
कम्पनाज्योतिर्दर्शनादिति प्रमिताधिकरणशेषः सम्पूर्णः एवञ्च षष्ठमधिकरणं सम्पूर्णं तन्मध्ये नवमं दशमम् एकादशम् इत्येवं रूपेण प्रमिताधिकरणगर्भं देवताधिकरणं सप्तमम् अष्टमं नवमम् इति देवताधिकरणं मध्वधिकरणम् अपशूद्राधिकरणम् इति अधिकरणत्रयम् इत्यर्थः तदन्ते दशमम् अधिकरणम् अर्थान्तरत्वादिव्यपदेशाधिकरणम्